अथातो दोषोपक्रमणीयमध्यायं व्याख्यास्यामः इति स्महोरात्रयादयो महर्षयः। वातस्योपक्रमस्नेहस्वेदसंशोधनं मृदु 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 स्वाद्वं ललवणोष्णानि भोज्यान्यभ्यङ्गमर्दनं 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 वेष्टनन्त्रासनं सेको मद्यं पैष्टिकगौडिकं वेष्टनन्त्रासनं सेको मद्यं पैष्टिकगौडिकं वेष्टनन्त्रासनं सेको मद्यं पैष्टिकगौडिकं वेष्टनन्त्रासनं सेको मद्यं पैष्टिकगौडिकं वेष्टनन्त्रासनं सेको मद्यं पौष्टिकगौडिकं वेष्टनन्त्रासनं सेको मद्यं पैष्टिकगौडिकं वेष्टनन्त्रासनं सेको मद्यं पैष्टिकगौडिकं स्निग्धोष्णाबस्तयो बस्तिनियमः सुखशीलता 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 दीपनैः पाचनैः सिद्धाः स्नेहाश्चानेकयोनयः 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 विशेषान्मेद्यपिशितरसतैलानुवासनं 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 पित्तस्य सर्पशः पानं स्वादुशीतैर्विरेचनं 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 स्वादुतिक्तकषायाणि भोजनान्यौषधानि च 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 सुगन्धिशीतहृद्यानां गन्धानामुपसेवनं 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 कंठे गुणानां हाराणां मणीनाम् उरसाधृतिः कंठे गुणानां हाराणां मणीनाम् उरसाधृतिः कंठे गुणानां हाराणां मणीनाम् उरसाधृतिः
कंठे गुणानां हाराणां मणीनाम् उरसा धृतिः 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 कर्पूरचन्दनो क्षीरैरनुलेपः क्षणे क्षणे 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 प्रदोषश्चन्द्रमास्सौधं हारिगीतं हिमोनिलः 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 अयन्त्रणसुखं मित्रं पुत्रः सन्दिग्धमुग्धवाक् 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 छन्दानुवर्तिनोदाराः प्रियाः शीलविभूषिताः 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 शीताम्बुधारागर्भाणि गृहाण्यद्यानुदीर्घिकाः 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 सुतीर्थविपुलस्वच्छ सलिलाशयसैकते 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 साम्भोजजलतीरान्ते कायमाने द्रुमाकुले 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 सौम्याभावाः पयःसर्पिर्विरेकश्च विशेषतः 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 श्लेष्मणो विधिना युक्तं तीक्ष्णं वमनरेचनं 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 श्लेष्मणो विधिना युक्तं तीक्ष्णं वमनरेचनं
अन्नं रूक्षाल्पतीक्ष्णोष्णं कटुदिक्तकषायकम् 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 दीर्घकालस्थितं मद्यं रतिप्रीतिः प्रजाग्रह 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 अनेकरूपो व्यायामश्चिन्तारूक्षं विमर्दनम् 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 विशेषादवमनञ्जूषः क्षौद्रं मेदोघ्नमौषधम् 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 धूमोपवासगण्डूषा निःसुखत्वं सुखाय च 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 उपक्रमः पृथग्दोषान् योऽयमुद्दिश्य कीर्तितः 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 संसर्गसन्निपातेषु तं यथा स्वं विकल्पयेत् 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 ग्रेष्मः प्रायो मरुत्पित्ते वासन्तः कफमारुते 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 मरुतो योगवाहित्वात् कफपित्ते तुषारदः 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 चय एव जयेद्दोषं कुपितं तु अविरोधयन् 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 चय एव जयेद्दोषं कुपितं तु अविरोधयन्
चय एव जयेद्दोषं कुपितं तव विरोधयन् चय एव जयेद्दोषं कुपितं तव विरोधयन् सर्वकोपे बलीयांसं शेषदोषा विरोधतः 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 प्रयोगशमये दिव्याधिमेकं योऽन्यमन्यमुदीरयेत् प्रयोगशमये दिव्याधिमेकं योऽन्यमुदीरयेत् प्रयोगशमये दिव्याधिमेकं योऽन्यमुदीरयेत् प्रयोगशमये दिव्याधिमेकं योऽन्यमुदीरयेत् प्रयोगशमये दिव्याधिं योऽन्यमन्यमुदीरयेत् प्रयोगशमये दिव्याधिं योऽन्यमन्यमुदीरयेत् पाठ्यभेदः प्रयोगशमये दिव्याधिं योऽन्यमन्यमुदीरयेत् प्रयोगशमये दिव्याधिं योऽन्यमन्यमुदीरयेत् नासौ विशुद्धशुद्धस्तु शमयेद्यो न कोपयेत् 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 व्यायामादुष्मणस्तैक्ष्ण्यादहिताचरणादपि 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 कोष्ठाच्छाखास्थ्यमर्माणि धृतत्वान् मारुतस्य च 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 दोषायान्ति तथा तेभ्यः स्रोतो मुखविशोधनात् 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 वृद्ध्याभिष्यन्दनात् पाकात् कोष्ठं वायोश्चनिग्रहात् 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 तत्रस्थाश्च विलम्बेरन् भूयो हेतुप्रतीक्षिणः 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 ते कालादिबलं लब्ध्वा कुप्यन्त्यन्याश्रयेष्वपि ते कालादिबलं लब्ध्वा कुप्यन्त्यन्याश्रयेष्वपि ते कालादिबलं लब्ध्वा कुप्यन्त्यन्याश्रयेष्वपि ते कालादिबलं लब्ध्वा कुप्यन्त्यन्याश्रयेष्वपि
ते कालादिबलं लब्ध्वा कुप्यन्त्यन्याश्रयेष्वपि ते कालादिबलं लब्ध्वा कुप्यन्त्यन्याश्रयेष्वपि ते कालादिबलं लब्ध्वा कुप्यन्त्यन्याश्रयेष्वपि तत्रान्यस्थानसंस्थेषु तदीयामबलेषु तु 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 कुर्याच्चिकित्सां स्वामेव बलेनान्याभिभाविषु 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 आगन्तुं शमयेद्दोषं स्थानिनं प्रतिकृत्य वा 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 प्रायस्तिर्यग्गतादोषाः क्लेशयन्त्यातुरांश्चिरं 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 कुर्यान्न तेषु त्वरया देहाग्निबलवित्क्रियां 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 शमयेत्तान् प्रयोगेण सुखं वा कोष्ठमानयेत् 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 ज्ञात्वा कोष्ठप्रपन्नांश्च यथासन्नं विनिर्हरेत् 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 श्रोतोरोधबलभ्रंश गौरवानिलमूढताः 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 आलस्यापक्तनिष्ठीव मलसंगा रुचिक्लमाः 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 लिंगं मलानां सामानां निरामाणां विपर्ययः
लिंगम मलानां सामानां निरामाणां विपर्ययः लिंगम मलानां सामानां निरामाणां विपर्ययः लिंगम मलानां सामानां निरामाणां विपर्ययः लिंगम मलानां सामानां निरामाणां विपर्ययः लिंगम मलानां सामानां निरामाणां विपर्ययः लिंगम मलानां सामानां निरामाणां विपर्ययः ऊष्मणोऽल्पबलत्वेन धातुमाद्यमपाचितम् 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 दुष्टमामाशयगतं रसमामं प्रचक्षते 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 अन्ये दोषेभ्य एवाति दुष्टेभ्योऽन्योन्यमूर्च्छनात् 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 कूद्रवेभ्यो विषस्यैव वदन्त्यामस्य सम्भवम् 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 आमेन तेन सम्पृक्ता दोषादुष्याश्च दूषिताः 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 सामा इत्युपदिश्यन्ते ये च रोगास्तदुद्भवाः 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 सर्वदेहप्रविसृतान् सामान् दोषान् न निर्हरेत् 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 लीनान् धातुष्वनुत्क्लिष्टान् फलादामाद्रसानिव लीनान् धातुष्वनुत्क्लिष्टान् फलाद्रामाद्रसानिव लीनान् धातुष्वनुत्क्लिष्टान् फलादामाद्रसानिव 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 आश्रयस्य हि नाशाय ते स्युर्दुर्निर्हरत्वतः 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 आश्रयस्य हि नाशाय ते स्युर्दुर्निर्हरत्वतः
आश्रयस्य हि नाशाय ते स्युर्दुर्निर्हरत्वतः आश्रयस्य हि नाशाय ते स्युर्दुर्निर्हरत्वतः पाचनैर्दीपनैस्नेहैस्तान् स्वेदैश्च परिष्कृतान् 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 शोधयेच्छोधनैः काले यथासन्नं यथा बलं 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 हन्त्याशु युक्तं वक्त्रेण द्रव्यमामाशयान्मूलान् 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 घ्राणेन चोर्ध्वजत्रूत्थान् पक्वाधानाद्गुदेन च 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 उत्क्लिष्टानध ऊर्ध्वं वा न चामान् वहत स्वयम् उत्क्लिष्टानध ऊर्ध्वं वा न चामान् वहत स्वयम् उत्क्लिष्टानथ ऊर्ध्वं वा न चामान् वहत स्वयम् उत्क्लिष्टानध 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 ऊर्ध्वं वा न चामान् वहत स्वयम् धारयेदौषधैर्दोषान् विधृतास्ते हि रोगदाः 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 प्रवृत्तान् प्रागतो दोषानुपेक्षेत हिताशिनः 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 विबद्धान् पाचनैस्तैस्तैः पाचयेन्निर्हरेत वा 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 श्रावणे कार्तिके चैत्रे मासि साधारणे क्रमात् श्रावणे कार्तिके चैत्रे मासि साधारणे क्रमात् श्रावणे कार्तिके चैत्रे मासि साधारणे क्रमात् श्रावणे कार्तिके चैत्रे मासि साधारणे क्रमात्
श्रावणे कार्तिके चैत्रे मासि साधारणे क्रमात् श्रावणे कार्तिके चैत्रे मासि साधारणे क्रमात् श्रावणे कार्तिके चैत्रे मासि साधारणे क्रमात् ग्रीष्मवर्षा हिमचितान् वायवादीन् आशुनिर्हरेत् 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 अत्युष्णवर्षशीता हि ग्रीष्मवर्षा हिमागमाः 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 सन्धौ साधारणे तेषां दुष्टान् दोषान् विशोधयेत् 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 स्वस्थवृत्तमभिप्रेत्य व्याधौ व्याधिवशेन तु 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 कृत्वा शीतोष्णवृष्टीनां प्रतीकारं यथायथं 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 प्रयोजयेत् क्रियां प्राप्तां क्रियाकालं नहापयेत् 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 युञ्जादनन्नमन्नादौ मध्येन्ते कबलान्तरे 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 ग्रासे ग्रासे मुहुस्सान्नं सामुद्गन्निषिचौषधं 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 कफोद्रेके गदेनन्नं बलिनो रोगरोगिणोः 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 कफोद्रेके गदेनन्नं बलिनो रोगरोगिणोः
अन्नादौ विगुणे पाने समाने मध्ये ईर्ष्यते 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 व्यानेन्ते प्रातराशस्य सायमाशस्य तूत्तरे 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 ग्रासग्रासान्तयोः प्राणे प्रदुष्टे मातरिश्वनि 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 मुहुर्मुहुर्विषच्छर्दिहिद्मात्रट् श्वासकाशिषु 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 योज्यं सभोज्यं भयषज्जं भोज्यैश्चित्रैररोचके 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 कंपाक्षेपकहिद्मासु सामुद्गं लघुभोजनं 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 ऊर्ध्वजत्र विकारेषु स्वप्नकाले प्रशस्यते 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 इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने दोषोपक्रमणीयो नाम त्रयोदशोऽध्यायः।